पौरुषेयम् अपौरुषेयं च वाक्यम् एतदपि दृष्टमस्ति अस्माभिः। सव्येतरविषाणयोरिव कार्यकारणभावः न उपपद्यते पौर्वापौरविपर्ययात्। गंगायां घोषः इत्यादौ तटाद्यर्थमात्रबोधनविरतायाः लक्षणायाश्च कुतः शीतत्वपावनत्वादि व्यङ्ग्यबोधकता एतदपि ह्यः दृष्टमस्ति। गंगायां घोषः इति वाक्ये प्रयुक्ते सति गंगातीरे घोषः इति लक्ष्यार्थः स्वीकृतः, परन्तु शीतत्वपावनत्वादयः अर्थाः अपि प्रतीयन्ते। अपि च तेषामर्थानां प्रतिपादनार्थमेव वाक्यप्रयोगात् सः अर्थः कया वृत्त्या लभ्यते इति प्रश्नः भवति। अभिधया न भवति संकेताभावात्, लक्षणया न संभवति। गंगातीरे घोषः इति वाक्ये स्वीकृते सति पुनः लक्षणा न उत्पद्यते। तस्मात् लक्षितलक्षणा इति कैश्चित् यदुक्तं तदपि न युज्यते इत्यपि अस्माभिः दृष्टं। तेन तुरीया वृत्तिः उपास्या एवेति निर्विवादमेतत्। तुरीया नाम चतुर्थी वृत्तिः, अभिधा तात्पर्यं लक्षण व्यञ्जन। व्यञ्जनावृत्तिः स्वीकरणीया भवत्येव। इतः परम् अयं ग्रन्थकारः व्यञ्जनायाः स्वीकार्यत्वं पुनः प्रतिपादयितुम् अग्रिमकारिकां रचयति। व्यङ्ग्यः अर्थः वाच्यात् भिन्नः अस्ति। व्यङ्ग्यः अर्थः वाच्यात् अत्यन्तं भिन्नः, लक्ष्यादपि भिन्नः इति प्रतिपादयितुं बहूनि कारणानि उपस्थापयति। तदर्थम् इमां कारिकां करोति। किञ्च बोद्धृस्वरूपसंख्यानिमित्तकार्यप्रतीतिकालानाम् आश्रय विषयादीनां भेदात् भिन्नः अभिधेयतो व्यङ्ग्यः। अभिधेयतः व्यङ्ग्यः भिन्नः। अभिधेयः नाम अभिधया प्रतिपाद्यः अर्थः वाच्यः। अभिधेयतः वाच्यार्थात् व्यङ्ग्यः भिन्नः, पृथगेव भवति। तर्हि लक्ष्यः न स्वीकृतः इति चेत् अभिधा पुच्छभूततया लक्षणायाः अपि अत्रैव अन्तर्भावः मन्तव्यः। अभिधेयतः वाच्यार्थात् व्यङ्ग्यः भिन्नः अस्ति। किमर्थम्? केचन तत्र भेदाः सन्ति। बोद्धृभेदः, स्वरूपभेदः, संख्याभेदः, निमित्तभेदः, कार्यभेदः, प्रतीतिकालभेदः, आश्रयभेदः, विषयभेदः इति बहवः अत्र भेदाः विद्यन्ते वाच्यार्थस्य लक्ष्यार्थस्य च मध्ये, वाच्यार्थस्य व्यङ्ग्यार्थस्य च मध्ये भेदाः सन्ति। तद् भेदात् इत्यस्य कारिकायां बोद्धृस्वरूपसंख्यानिमित्तकार्यप्रतीतिकालानाम् आश्रय विषयादीनां भेदात् अभिधेयतः व्यङ्ग्यः भिन्नः। एकैकमिदानीं सः वृत्तिभागेन दर्शयति। वाच्यार्थव्यङ्ग्यार्थयोर्हि पद तदर्थमात्रज्ञाननिपुणैः वैयाकरणैरपि सहृदयैरेव च संवेद्यतया बोद्धृभेदः। प्रथमः भेदः अस्ति बोद्धृभेदः। बोद्धा नाम ज्ञाता श्रोता। शब्दप्रयोगः यः अस्माभिः क्रियते तस्य ज्ञाता श्रोता सः बोद्धा। अत्र बोद्धरिभेदः अस्ति इति वदति। सामान्यतः वाच्यः अर्थः सर्वैः ज्ञातो भवति।
संकेतग्रहणं यस्य यस्य अस्ति तस्य तस्य वाच्यः अर्थः ज्ञातो भवति। संकेतग्रहणं नास्ति चेत् कस्यचिदपि अर्थग्रहणे प्रवेश एव न सम्भवति, भाषायां प्रवेश एव न सम्भवति। अस्मात् शब्दात् अयमर्थो बोद्धव्यः इति नयेन संकेतग्रहणम् अस्ति चेदेव पदपदार्थानां सम्बन्धः ज्ञातो भवति। सम्बन्धे ज्ञाते सति एतेन शब्देन सः अर्थः बोध्यते इति तु ज्ञायते। संकेतः किं करोति? सम्बन्धं ज्ञापयति। पदपदार्थानां सम्बन्धस्तु नित्य एव अस्ति। नित्याः शब्दार्थसम्बन्धाः प्रसिद्धमेव अस्ति वाक्यमेतत्। मीमांसाशास्त्रेऽपि अस्ति, व्याकरणशास्त्रेऽप्यस्ति, अन्यत्र अप्यस्ति। नित्याः शब्दार्थसम्बन्धाः सम्बन्धाः सर्वदा एव वर्तन्ते इत्यस्ति। प्रलयकालेऽपि सम्बन्धः अस्ति इति उच्यते। सृष्टिकाले पुनः ईश्वरः किं करोति? अस्मात् शब्दात् अयमर्थो बोद्धव्यः इति पुनः सम्बन्धं ज्ञापयति। संकेतः सम्बन्धज्ञापकः। अस्माकं संस्कृताध्ययनात् पूर्वं किमासीत्? कस्य शब्दस्य कः अर्थः इति न ज्ञायते स्म। किमर्थं न ज्ञायते स्म? पदपदार्थानां सम्बन्धः न ज्ञातः। अस्य शब्दस्य एतेन वस्तुना साकमेव सम्बन्धः, तस्मात् एषः शब्दः तद् वस्तु प्रतिपादयति इति ज्ञानं नासीत्। तस्मात् शब्दप्रयोगः श्रुतश्चेदपि अर्थज्ञानं न भवति स्म पूर्वम्। इदानीं किं जातम्? अस्य शब्दस्य अयं पदार्थः अर्थः भवति, अस्य शब्दस्य तद्वस्तु अर्थः इति तयोः सम्बन्धः यदा ज्ञातः तदा शब्दप्रयोगे सति अर्थज्ञानं भवति। अस्माकं तत्सम्बन्धज्ञानात् पूर्वमपि सम्बन्धस्तु आसीदेव। आसीत् खलु सम्बन्धः? तर्हि सम्बन्धः नित्यः, सम्बन्धज्ञानम् अनित्यं भवति अस्माकं। संकेतः किं करोति? पदपदार्थानां सम्बन्धं ज्ञापयति। यस्य यस्य संकेतग्रहणमस्ति तस्य तस्य पदपदार्थसम्बन्धज्ञानात् शाब्दबोधः अपि भवति। वाच्यः अर्थः संकेतज्ञानवतः सम्भवत्येव, वाच्यार्थज्ञानं भवत्येव। किन्तु यः सहृदयः न भवति सः वैयाकरणः अस्तु, मीमांसकः अस्तु, वेदान्ती भवतु, निरुक्तशास्त्रज्ञो वा भवतु, सः यदि सहृदयः न भवति तर्हि व्यङ्ग्यार्थग्रहणं न भवति। बहवः तादृशाः सन्ति बुद्धिमन्तः। व्यञ्जनात्मकवाक्यप्रयोगे कृते सति व्यङ्ग्यमर्थं ग्रहीतुं न पारयति। बहवः बुद्धिमन्तः तादृशाः सन्ति। जोक् उच्यते चेत् किम् उक्तम् इत्येव पृच्छति। व्यङ्ग्यमर्थं सः इत्थम् इति ग्रहीतुं न पारयति। तस्य भावः पदपदार्थज्ञानं सम्पन्नं वाच्यस्तरे। एतेन किं सिद्ध्यति? वाच्यार्थग्रहीतारः अन्ये, व्यङ्ग्यार्थग्रहीतारः अन्ये इति बोद्धृषु भेदः अनुभूयते। भेदः यदि नास्ति तर्हि सः अर्थः सर्वैः गृहीतः स्यात्। वाच्यार्थात् यदि सः पृथक् नास्ति तर्हि सर्वैर्गृहीतः स्यात्। कारणं बहु सम्यक् उपस्थापितवान् अस्ति। बोद्धृभेदः अस्ति। व्यङ्ग्यः अर्थः सहृदयभिन्नैः न ज्ञायते। मीमांसकादिभिः कर्कशमनस्कैः व्यङ्ग्यार्थः न ज्ञायते।
व्यङ्ग्यार्थभावना एव न भवति तेषाम्। अत्यन्तं वाच्यस्तरे संलग्नाः भवन्ति। केचन मया दृष्टाः सन्ति गणितज्ञाः, विज्ञान क्षेत्रे निपुणाः, अत्यन्तं वास्तवमात्रं पश्यति, अत्यन्तं वास्तवं यदस्ति तदेव पश्यति। वैज्ञानिकस्य पुरस्तात् केचन मूर्खाः सन्ति लोके, ते तु वृक्षे स्थातुं योग्याः इति उच्यते चेत् किमर्थं वृक्षे स्थातुं योग्याः, भूमौ जलं न भवति इति वा, अथवा किमपि केमिकल् इफेक्ट् किमपि भवति एवं चिन्तयति। व्यङ्ग्यार्थग्रहणं न भवति, अत्यन्तं वास्तवेव लग्नो भवति। मौल्यग्रहणं यस्य न भवति तस्य व्यङ्ग्यार्थग्रहणं भवति। मौल्यानि व्यङ्ग्यस्वरूपेणैव भवन्ति जगति। वास्तवमन्यत् मौल्यमन्यत्। वास्तवमन्यत्। उदाहरणं माता इत्युच्यते। माता कीदृशी अस्ति? मातायाः फैक्ट वास्तवं किम् अस्ति? मातुः देहः एवं चर्म, मांसं, रक्त इत्यादिभिः पदार्थैः कृतः पिण्डः, प्राणाः, अन्यत् किम् अस्ति? फैक्ट जीवात्मा। वैज्ञानिकाः अङ्गीकुर्वन्ति वा न वा, भवतु आत्मा अस्ति। एवं आत्म बुद्धि मन इंद्रिय प्रवृत्तीनां पिण्डस्य माता। माता नाम तावदेव समाप्तम्। किन्तु तत् अतिक्रम्य यः पश्यति, माता नाम वस्तुतः सर्वश्रेष्ठ गुरुः, तद् मौल्यं। माता नाम मम देवता। माता वस्तुतः देवता इति तु फैक्ट दर्शिना द्रष्टुं न शक्यम्। यः केवलं फैक्ट मध्ये मग्नः अस्ति सः तादृशमर्थं न पश्यति। मौल्यमन्यत्। हृदयसंस्कारेण मौल्यज्ञानं भवति। तस्मात् व्यङ्ग्यस्य अर्थस्य वाच्यस्य अर्थस्य च बोध्रुषु भेदः वर्तते एव। बोध्रुषु भेदः अस्ति इति कारणादेव ज्ञायते वाच्यार्थः अन्यः, व्यङ्ग्यार्थः अन्यः। क्वालिफिकेशन् एव भिन्नमस्ति। सहृदय अस्ति चेत् तादृशमर्थं ग्रहीतुं पारयति, तद्भिन्नः न। तस्मात् बोध्रुभेदः। दर्पणकारः किं कथयति? वाच्यार्थव्यङ्ग्यार्थयोरिः पद तदर्थमात्रज्ञान निपुणैः। पदं तदर्थज्ञानं, पदज्ञानं तदर्थज्ञानं। अस्य शब्दस्य अयमर्थः, अस्य शब्दस्य मूलम् अयं धातुः, अयं प्रत्ययः इत्यादिरूपेण व्याकरणसरण्या ज्ञानम् अस्ति चेदपि सः यदि न सहृदयः तर्हि तस्य वाच्यव्यङ्ग्यार्थयोः पृथक् ग्रहणं न भवति, अथवा व्यङ्ग्यार्थज्ञानमेव न भवति। तदेव उक्तं तेन पद तदर्थमात्रज्ञान निपुणैः वैयाकरणैरपि सहृदयैरेव। काव्यस्थले अथवा अन्यत्र व्यङ्ग्यस्थले सः वैयाकरणः अस्तु नैरुक्तः अस्तु यः कोऽप्यस्तु व्यङ्ग्यार्थग्रहणं करोति चेत् सः तत्काले सहृदय एव स्यात्। सहृदयत्वमाहात्म्यात् तमर्थं गृह्णाति। तर्हि वैयाकरणत्वमाहात्म्यात् कमर्थं गृह्णाति? वाच्यार्थमात्रं गृह्णाति। वैयाकरणत्वमिति माहात्म्यं यदस्ति
तेन वाच्यार्थमात्रं गृह्णाति। व्याकरणशास्त्रेण शब्दार्थज्ञानं यत् सम्भवेत् तत् केवलं वाच्यस्तरीयं, व्यङ्ग्यस्तरीयं नैव भवति। प्रकृतिप्रत्ययादिभिः निष्पद्यमानः अर्थः न व्यङ्ग्यः। तस्मात् व्यञ्जनास्थले व्यङ्ग्यमर्थं गृह्णन् कश्चन वैयाकरणः अपि व्यङ्ग्यार्थग्रहणावच्छेदेन सह सहृदय एव स्यात्। सहृदयत्वमाहात्म्यात् तमर्थं गृह्णन् अस्ति इत्येव चिन्तनीयं। वैयाकरणत्वमाहात्म्यात् नैव भवति तत्। एवं वैयाकरणैरपि सहृदयैरेव च संवेद्यतया बोद्धृभेदः अस्ति। भ्रम धार्मिक इत्यादौ क्वचित् वाच्ये विधिरूपे निषेधरूपता, क्वचित् निशेषचन्दनम् इत्यादौ निषेधरूपे विधिरूपतया च स्वरूपभेदः। द्वितीयं भेदं दर्शयति स्वरूपभेदः। वाच्यस्य यत् स्वरूपं व्यङ्ग्यस्य यत् स्वरूपं तयोर्मध्ये तत्त्वतः एव भेदः अस्ति। तत्त्वं नाम तस्य मूललक्षणं। तयोर्मध्ये तत्त्वतः एव भेदः अस्ति, स्वरूपतः एव भेदः अस्ति इति ज्ञायते। कथं ज्ञायते? भ्रमधार्मिकविस्रब्धः इति श्लोकः अस्माभिः पूर्वं दृष्ट एव अस्ति। भ्रमधार्मिकविस्रब्धः सः शुनकः अद्य मारितस्तेन गोदानदी कञ्जकुच्छवासिना दृप्तसिंहेन इत्यत्र यः धार्मिकः अस्ति सः तत्प्रदेशं प्रति प्रतिदिनं गच्छति। गमनकाले तत्प्रदेशस्य प्रारम्भभागे कुत्रचित् शुनकः कोऽपि तस्य पीडकः आसीत्। अद्यापि केचन सन्ति शुनकात् बिभ्यन्ति। गृहमागच्छन्ति चेत् गेट् समीपम् आगत्य शुनकं गृह्णात् ओहो इति ततः एव उच्चैः गर्जति सः। तादृशाः शुनकाः भवन्ति। धार्मिकस्यापि सः कश्चन क्लेशः आसीत्। अपि च तयापि सः कथञ्चित् वारणीयः अस्ति। यतोहि तस्य सङ्केतस्थानं सः प्रदेशः। तेनैव सा जीवति। धार्मिकः तत्र पुनः पुनः प्रविशति चेत् किं भवति? क्लेशः भवति तस्याः। तस्मात् तस्याः चित्ते किम् अस्ति? अयं धार्मिकः अत्र नागच्छेत्। अरे धार्मिका प्लीस् अत्र मा गच्छतु इति विवक्षितः अर्थः अस्ति। तदा किं वक्तव्यं? मा गच्छतु इति साक्षात् उच्यते चेत् सः अन्यथापि गृह्णाति। किमर्थम् इत्यादिकं पृच्छति। उत्तरं भिन्नं भिन्नं वक्तव्यम् आपतेत्। तदर्थं सा किं कृतवती? भ्रमधार्मिकविस्रब्धः इत्यादि वाक्ये सा तव अत्र मार्गबाधकः यः शुनकः अस्ति सः तेन दृप्तसिंहेन मारितः इत्यनेन किमुक्तं जातमिदानीम्? अतिसर्गः कृतः जातः अस्ति। अतिसर्गः नाम अनुज्ञा। सिद्धस्य अनुज्ञा अतिसर्गः इत्युच्यते। लोट् प्रयोगः सम्भवति खलु। प्रेषातिसर्ग प्राप्तकालेषु कृत्याश्च विधिः सम्भवति। लोट् प्रयोगात् भ्रम। अतिसर्गः नाम सिद्धानुज्ञा। कश्चन कुत्रचित् गन्तुमुद्युक्तः अस्ति। मया पृच्छ्यते कुत्र गच्छति भवान् इति। तदा सः कथयति अहं
हौरापुरप्रदेशं प्रति गन्तुमिच्छामि इति वदति। ओ तत्र गच्छति वा? तर्हि ह्यः तत्र स्ट्रैक् आसीत्, अद्य तु नास्ति, हा गच्छतु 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 इति मया उक्तं। गमनं तस्य सिद्धमेव अस्ति, मम आज्ञया तत् न साधितं। गमनं सिद्धमेव अस्ति, सिद्धस्य अनुज्ञा प्रदत्ता, गच्छतु, तत्रापि लोट एव भवति। तदेव भ्रमः। विधिः इति उच्यते अयम् अतिसर्गात्मकः विधिः। धार्मिका भ्रम। शुनकः यः अथवा बाधकः अस्ति सः दृप्तसिंहेन मारितः अस्ति, भ्रम वाच्यार्थस्तरे सम्भवति। किन्तु सः तस्याः वाक्यं यदा अग्रे परिशीलयति तदा तस्मिन् प्रदेशे सिंहस्य सत्वं भावः, सिंहस्य अस्तित्वं प्रतीयते। गोदातीरकच्छकुञ्जवासिना दृप्तसिंहेन मारितः, गोदातीरकच्छकुञ्जवासी अस्ति। तर्हि अत्रापि भ्रमणं मया न कर्तव्यम्, अत्र तु मया भ्रमणं न कर्तव्यम्। भ्रम भ्रम इति वाच्यस्तरे, मा भ्रम इति व्यङ्ग्यस्तरे सिद्ध्यति। किमर्थमेवम् एषः कथयति? वाच्यस्य स्वरूपं किं? विद्यात्मकत्वं। विद्यात्मकः वाच्यार्थः भ्रम, विधिः अस्ति तत्र। एवं करोतु, विधिः अस्ति वाच्यस्तरे, व्यङ्ग्यस्तरे मा भ्रम। प्रतिषेधात्मकः अर्थः व्यङ्ग्यः, विधिः अन्यः, प्रतिषेधः अन्यः एव। गतोस्तमर्कः इति वाक्ये प्रयुक्ते तत् सन्ध्यावन्दनं कुरु इत्याकारकः अर्थः वाच्यमेव इति केचन हठं कुर्युः, हठात् ब्रूयुः, तथा वक्तुं न शक्यमिति अवलापं कुर्युः। किन्तु तत्र पार्थक्यम् अस्ति चेदपि कदाचित् तत् पार्श्वे स्थापयामः। किन्तु अस्मिन् प्रसङ्गे भ्रम इति विधिः, मा भ्रम इति प्रतिषेधः। विधिः अन्यः, प्रतिषेधः ततः अत्यन्तं विरुद्धः। गच्छतु मा गच्छतु इत्यनयोर्मध्ये भेदस्तु अस्ति खलु, महान् अस्ति। तर्हि वाच्ये एव व्यङ्ग्यः इति वक्तुम् इदानीं न शक्यम्। स्वरूपतः एव भेदः अस्ति। वाच्यार्थः अस्मिन् स्थले स्वरूपतः विद्यात्मकः अस्ति, व्यङ्ग्यः अर्थः स्वरूपतः प्रतिषेधात्मकः अस्ति। स्वरूपे एव भिन्नता अस्ति चेत् वाच्यार्थः अन्यः, व्यङ्ग्यार्थः अन्यः इति वक्तव्यम्। बोध्रभेदः, स्वरूपभेदः। सत्यं। क्वचित् निःशेषच्युतचन्दनं स्तनतटम् इत्यादि श्लोके, सः श्लोकः अस्ति खलु, निःशेषच्युतचन्दनं स्तनतटं निर्मृष्टरागोधरः नेत्रे दूरमनञ्जने पुलकिता तन्वीतवेयं तनुः मिथ्यावादिनि दूति बान्धव जनस्य ज्ञातपीडागमे वापीं स्नातुमितो गतासि न पुनस्तस्या समस्यान्तिकम् इत्यस्मिन् श्लोके दर्पणकारस्य विवरणमत्र अस्मिन् प्रसङ्गे सम्यक्। पूर्वस्मिन् श्लोके किम् उक्तवान् अयं? तत्र वैपरीत्यसम्बन्धेन लक्षणा अस्ति इत्युक्तवान्। पूर्वं तथैव उक्तवान् अयम्। लक्षणा न भवति तत्र, एवमेव वक्तव्यम्। अत्र उक्तं खलु निःशेषच्युतचन्दनम् इत्यादौ निषेधरूपेण वाच्यार्थः अस्ति।
विधिरूपेण व्यङ्ग्यार्थः अस्ति। अर्थात् तत्र न गतासि, न गतासि प्रतिषेधात्मकः अर्थः वाच्यस्तरे, तत्र गता एव असि विद्यात्मकः अर्थः व्यङ्ग्यार्थः। सः लक्ष्यः इत्युक्तवान् पूर्वं, न लक्ष्यः। अत्र उक्तमेव सम्यक् अस्ति। जगन्नाथदीक्षितादिभिरपि एवमेव उक्तमस्ति। लक्षणावृत्तेः तत्र प्रसक्तिरेव न भवति। ब्रह्मधार्मिक इत्यत्र यथा न भवति तथा अत्रापि न भवति। कुतः प्रसज्यते लक्षणा? तदेव रन्तुमेव गतासि इति व्यङ्ग्यार्थः। गतासि इति आवश्यकमस्ति, न गतासि गतासि तावदेव स्वारस्यं मया गृहीतं। रन्तुमेव गतासि तत् सत्यम्। किन्तु सः अर्थः लक्षणया प्राप्यते इति तु न इत्यर्थः। यतोहि यथा अत्र मा भ्रम इत्यत्र भ्रम इति अर्थः सङ्गच्छते, प्रथमं सङ्गच्छते। यदि सः पर्यालोचनं करोति तदा गोदातीरे सिंहसत्त्वमस्ति, गोदातीरे एव सिंहः अस्ति, अत्र भ्रमणं न कर्तव्यम् इति तु भवति। क्वचित् बाध्यतया ख्यातिः, क्वचित् ख्यातस्य बाधनं पूर्वत्र लक्षणीयः स्यात् उत्तरत्राभिधैवतो इति कारिकायाः तात्पर्यम् एषः ग्रन्थकारः एव विवृतवान्। अत्रापि तथैव भवति। पर्यालोचने कृते सति ततः परं बाधः प्रतीयते, तत्र ध्वनिरेव इत्युक्तवान्। क्वचित् ख्यातस्य बाधनं प्रतिपादितस्य अर्थस्य परम् उत्तरकाले बाधः। पूर्वत्र लक्षणमेव स्यात्, उत्तरत्र अभिधैवतु। वाच्यस्तरेणैव अर्थः प्रतिपादितः, ततः व्यङ्ग्यार्थः लब्धः इति भवति। तर्हि स्वरूपे भेदः अस्ति। ब्रह्मधार्मिक इत्यादि श्लोकेभ्यः अस्माभिः ज्ञातुं शक्यते यत् वाच्यस्य स्वरूपमन्यदस्ति, व्यङ्ग्यस्य भिन्नमेव स्वरूपमस्ति, ज्ञातुं शक्यते। बोधर्भेदः जातः, स्वरूपभेदः अपि सिद्धः। इदानीं संख्याभेदः, संख्यायामपि वाच्यार्थव्यङ्ग्यार्थयोर्मध्ये भेदः दृश्यते। उदाहरणम् एषः उपस्थापयति। गतोस्तमर्कः इत्यादौ च वाच्यः अर्थः एक एव प्रतीयते, सत्यम्। गतोस्तमर्कः इति वाक्यं प्रयुक्तम्। तस्य कः अर्थः? गतः, यातः, अस्तम्, अगोचरताम्, अर्कः, सूर्यः। एकरूपेण एव वाच्यार्थप्रतीतिः भवति। गतोस्तमर्कः इति प्रयुक्ते सति नाना अर्थाः न स्फुरन्ति, एक एव प्रतीयते। किन्तु व्यङ्ग्यः अर्थः श्रोतृ प्रकरणादिभेदेन भिन्नः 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 भवति। एकस्मिन् वाक्ये एव तथा अस्माभिः द्रष्टुं शक्यम्। गृहे स्थितः कश्चन स्वामी, गृहस्वामी सायङ्काले कथयति, उच्चैः उक्तवान् गतोस्तमर्कः इति उच्चैः उक्तवान्। तद्वाक्यं श्रुत्वा तस्य भार्या पाककार्यार्थं प्रवृत्ता। तदेव वाक्यं श्रुत्वा तस्य स्वामिनः भृत्यः
गामानेतुं निर्गतवान्। गतोऽस्तमर्कः तस्य पुत्रः सन्ध्यावन्दनं कर्तुम् उद्युक्तो जातः। तस्य वर्कर्स् जनाः गृहं गन्तुम् उद्युक्ताः। अरे, एकमेव वाक्यं प्रयुक्तम्, एक एव वाच्यार्थः, नाना व्यङ्ग्यार्थः। एतेनापि ज्ञायते एकरूपेण एव वाच्यार्थः अत्र अस्ति, किन्तु व्यङ्ग्यार्थः नानारूपेण सम्भवति। एतेन ज्ञायते व्यङ्ग्यः अन्यः, वाच्यः अन्यः। कथमस्ति? एकमेव वाक्यम् एवं कार्यं करोति। अन्य श्रोताराः सन्ति चेत् तेपि तथा कुर्युः। तस्य पार्श्वगृहे स्थितः कश्चन दुष्टः अस्ति चेत् तर्हि इदानीं मया चौर्यकार्यार्थं प्रवृत्तिः करणीया अस्ति, उचितः कालः इति गृह्णाति। गतोऽस्तमर्कः। अभिसारिका कापि शृणोति चेत् ओ तर्हि मया अभिसरणं कर्तव्यम् इति चिन्तयति। संख्याभेदः सम्भवति। वाच्यार्थस्तु एकरूपी। गतः अस्तम् अर्कः, गतः यातः अस्तम् अगोचरताम् अर्कः सूर्यः। अन्यः अर्थः नैव भवति। गतोऽस्तमर्कः इत्यादौ च वाच्यः अर्थः एक एव प्रतीयते। व्यङ्ग्यस्तु तद्बोध्रादिभेदात्, तद्बोध्रादिभेदात् नाम वाच्यार्थस्य बोधायः जनः तिष्ठति पुरस्तात्, तस्य भेदात् अर्थात् भिन्नः जनः अस्ति इति कारणं, भिन्न जनानां वर्तमानत्वात् किं भवति? क्वचित् कान्तम् अभिसर, कान्तम् अभिसर, कान्तम् उद्दिश्य गच्छतु। वेश्यास्त्री सायंकाले तथा करोति इत्युच्यते। कान्तम् अभिसरति, कान्तम् अनुसृत्य गच्छति। गतोऽस्तमर्कः इति वाक्ये उक्ते सति ओ कान्तम् अभिसर। भृत्यः शृणोति चेत् किं भवति? गावः निरुन्ध्यन्ताम्, तथा भवति। प्रातःकाले चरणार्थं तत्र स्थिताः गावः सम्प्रति निरुन्ध्यन्ताम्, बध्यन्ताम्, भृत्यं प्रति भवति। नायकस्य अयम् आगमनावसरः। कदाचित् किं भवति? प्रियतमायाः गृहं प्रति गन्तुम् इच्छति प्रियतमः। तदा इदं वाक्यं श्रुत्वा सः चिन्तयति सम्प्रति न किमस्ति अत्र? नायकस्यागमनावसरः इति। नायकस्य आगमनार्थं नायिका सज्जीभवनीया अस्ति। नायिका सख्या उक्तं गतोऽस्तमर्कः नायकागमनकालः उपस्थितः अस्ति, सज्जा भव इत्यर्थः। संतापोऽधुना नास्ति इत्यपि अर्थः भवति। ग्रीष्मकाले तत् स्पष्टतया अनुभूयते। सायंकाले अस्माभिः सूर्यः यदा अत्यन्तम् अस्तं गच्छन्निव दृश्यते तदा बहिः सञ्चारः क्रियते चेत् सम्यक् भवति। मध्याह्नकाले गच्छामश्चेत् आतपः भवति। गतोऽस्तमर्कः इत्यस्य अर्थः सम्प्रति सन्तापः नास्ति। सञ्चरणादिकं बाह्यप्रदेशे इदानीं कर्तुं शक्यम् इति सिद्ध्यति।
संतापोऽधुना नास्ति इत्यादि रूपेण अनेकः इति संख्याभेदः अनेकः संभवति अयं व्यङ्ग्यार्थः एक एव संभवति वाच्यार्थः वाच्यार्थस्तरे नानार्थशब्दप्रयोगाः दृश्यन्ते यथा सर्वदो माधवः पायात् सयो गंगाम् अधीधरत् सर्वदा उमाधवः पायात् सर्वदः माधवः पायात् विष्णुपरकः शिवपरकश्च अर्थः दो भिन्नौ अर्थौ इति द्वौ अपि वाच्यौ एव संकेतनिमित्तकत्वात् संकेतनिमित्तकः अर्थो वा कस्यचित् शब्दस्य सहस्रम् अर्थाः सन्तु संकेतार्थाः ते सर्वे एव वाच्याः हरिशब्दस्य बहवः अर्थाः सन्ति सर्वे एव वाच्याः इत्येव स्वीक्रियते भिन्नाः न भवन्ति भिन्नाः सन्ति चेदपि व्यङ्ग्यत्वं नास्ति अत्र गतोस्तमर्कः इति वाक्ये प्रयुक्ते सति कान्तम् अभिसर गावः निरुन्ध्यन्ताम् इत्यादयः भिन्नाः ये अर्थाः प्रतीयन्ते ते वाच्याः इति वक्तुं न शक्यं किमर्थं संकेतो नास्ति गतः अस्तमर्कः इति शब्दसमूहस्य कान्तम् अभिसर गावः निरुन्ध्यन्ताम् इत्यस्मिन् अर्थे नास्ति संकेतः संकेतः नास्ति चेत् सः वाच्यार्थः अपि न भवति लक्ष्यार्थः अस्तु लक्षणाप्रवृत्तौ कारणं न विद्मः भवतां लक्षणा प्रवर्तताम् अस्माकं लक्षणा न प्रवर्तते नैयायिकादीनां लक्षणा कथञ्चिदपि प्रवर्तते काकेभ्यः दधि रक्षताम् इत्यत्र लक्षणा इति प्रतिपादयन्ति तत् असत् व्यञ्जना इत्येव वक्तव्यम् तत्र कारणमस्ति भवतां लक्षणा वेश्यावदस्ति यत्र कुत्रापि प्रवर्तते व्यभिचारिणी ध्वनिस्तरेपि लक्षणा अस्ति इति वदन्ति ध्वन्यर्थ एव नास्ति इति प्रतिपादयन्ति लक्षणा एव भवतां लक्षणा यत्र कुत्रापि गच्छति येन केनचित् पुरुषेण साकं सम्भाषणं यत्किमपि करोति आलङ्कारिकाणां लक्षणा तथा साध्वी स्त्रियो भवति यद्वृत्तं तदेव करोति नैयायिकानां तथा नास्ति तेषां मूलोच्छेदेव तथा अस्ति गौतमः निराकृतः अस्ति गौतममहर्षिरेव उत्पाटितः स्वर्गे स्थित्वा दुःखं कुर्वन् अस्ति अरे मम शास्त्रं नाशितवन्तः भवन्तः भवतां कल्याणं न भवति अवश्यम् वैयाकरणाः मुनिसूत्रानुसारेणैव शास्त्रं संरक्षन्ति वेदान्तिनः मुनिसूत्रानुसारेणैव शास्त्रं संरक्षन्ति शास्त्रव्याख्यानं तथा अस्ति मुनिसूत्रमेव आश्रितवन्तः इति न मुनिसूत्रानुसारेण व्याख्यानमस्ति ब्रह्मसूत्रं सूत्रं भाष्यं तथैव भवति पुनः मीमांसकाः अपि जैमिनिसूत्राणि गृह्णन्ति योगशास्त्रेपि सूत्राणि गृहीत्वा एव व्याख्यानं दृश्यते तथैव विवरणं सूत्रम् उच्चारे एव अग्रे विवरणं सूत्रं विना न विवरणं सूत्रम् उच्चारे विवरणं न्यायशास्त्रे कुत्रापि सूत्रोच्चारः न दृश्यते वृथा कथयति तत्र वस्तुतः गौतमन्यायः नास्ति प्राचीनन्यायः बहु सुन्दरः अस्ति सः न्यायः नास्ति
नवीनन्यायः इति कश्चन रोगः एव अस्ति। तो तैः किं प्रतिपादनीयं किं न प्रतिपादनीयम् इत्येव न ज्ञायते। न्यायप्रियाः सन्ति वा अत्र? भवान् न्यायप्रियो वा? भवान् न्यायप्रियः तर्हि नवीनन्यायस्थान् दोषान् भवान् किञ्चित् दूरीकरोतु। सत्यं गौतमन्यायस्य अन्यायः एव न्यायशास्त्रे दृश्यते। कपालद्वयसंयोगात् घटः भवति इत्यस्ति। नैयायिकः प्रायः गदाधरो वा कः इति न ज्ञायते, जयन्तभट्टो वा कः इति न ज्ञायते, कश्चन फैक्ट्री स्थापितवान्। केवलं तस्य फैक्ट्री मध्ये कपालानामेव उत्पादनं पूर्वं क्रियते। हाफ उत्पादनं क्रियते, अन्यत्र तस्य जॉइंट कुर्वन्ति फैक्ट्री कार्ये। तस्मात् तैः तथा उक्तमस्ति यदहम् अन्यत्र कंपनी मध्ये कुत्रापि कलशः तथा न उत्पाद्यते, कुम्भकारः अपि तथा न उत्पाद्यते। कपालद्वयसंयोगेन घटः अस्ति खलु, एवं न्यायशास्त्रे अस्ति खलु, कपालद्वयसंयोगेन घटः इत्युच्यते। हाफ एवं अत्र अर्धभागः अत्र अर्धभागः एवं जॉइंट क्रियते, पूर्णः घटः भवति। केवलं तेषां फैक्ट्री मध्ये एव, अन्यत्र न। टेक्नोलॉजी तथा। तो कलशं परिशीलयामश्चेत् जॉइंट न दृश्यते। एवं अनुभवं विना एव किमपि कण्ठेन किमपि कथयति। अनुभवेन साकं तस्य तुलनादिकं न करोति, किमपि प्रतिपादयति। किमुक्तवान्? बोध्र स्वरूप संख्या, बोध्रभेदः स्वरूपभेदः संख्याभेदः इति भेदत्रयं वाच्यार्थस्य लक्षार्थस्य च मध्ये अस्ति इति विवृतवान्। इतः परं निमित्तभेदः, निमित्तभेदः कः? वाच्यार्थस्य ग्रहणे व्यङ्ग्यार्थस्य ग्रहणे निमित्तं भिन्नमस्ति इति वदति। वाच्यार्थः शब्दोच्चारमात्रेण वेद्यः, एष तु तथाविध प्रतिभा नैर्मल्यादिना इति निमित्तभेदः। सत्यं, वाच्यार्थस्य ग्रहणे शब्दस्य उच्चारणमेव साधनं भवति। अयम् अर्थः इदानीं प्रतिपादितः इति ज्ञाने शब्दस्य उच्चारः वाच्यस्तरे। व्यङ्ग्यस्तरे किं भवति? व्यङ्ग्यार्थग्रहणे तावत् प्रतिभायाः नैर्मल्यमावश्यकम् इति वदति। प्रतिभा नाम प्रतिभानं स्फुरणशक्ति मनसः। तादृशे वाक्ये उक्ते सति वाच्यार्थः सः अस्ति, किन्तु व्यङ्ग्यार्थः भिन्न एव अस्ति इति स्फुरणं यदस्ति तत् स्फुरणमावश्यकम्। स्फुरणमपि स्पष्टमावश्यकम्। अस्पष्टमश्चेत् सः अर्थो वा अयमर्थो वा इति संशयः अपि भवति। तदेव सः उक्तवान्, तथाविध अर्थात् व्यङ्ग्यार्थग्रहणसमर्थ प्रतिभा नैर्मल्यं। नैर्मल्यं नाम वैशद्यं, स्वच्छता। स्फुरणशक्तेः स्वच्छता
स्पष्टता आवश्यकी व्यङ्ग्यार्थग्रहणे। तस्मात् यस्य तादृशप्रतिभान नैर्मल्यमस्ति सः व्यङ्ग्यमर्थं ग्रहीतुं पारयति। तस्मात् व्यङ्ग्यार्थग्रहणे उपायः अपि भिन्न एव, निमित्तं भिन्नम्। इदानीम् उच्चारमात्रेण भवन्तः अर्थं गृह्णन्ति, एवमेवमिति अर्थं गृह्णन्ति। कदाचित् अस्माकं किं भवति, व्यङ्ग्यार्थग्रहणं न भवति। कीदृशः व्यङ्ग्यार्थः अत्र अस्ति, कः मुख्यः इत्यादिकं न भवति। यतोहि तत्र स्फुरणसामर्थ्यम् अस्माकं पर्याप्तं न भवति। यस्य स्फुरणसामर्थ्यं बहु सम्यक् अस्ति सः व्यङ्ग्यरम् अर्थं गृह्णाति। तस्मात् निमित्तभेदः, कारणभेदः अप्यस्ति ग्रहणे। व्यङ्ग्यार्थः अन्यः, वाच्यार्थः अन्यः। ईदृशेषु अंशेषु व्यञ्जनायाः परिपन्थिनः विरोधिनः ये सन्ति ते किमपि न वदन्ति, तूष्णीं तिष्ठन्ति। सभामागत्यापि तिष्ठन्ति, कार्यान्तरमस्ति इति उक्त्वा गच्छति। उत्तरं प्रदातुं न शक्यम्, नैव शक्यते। स्वरूपभेदः अस्ति, संख्याभेदः अस्ति, अत्र उत्तरं नैव शक्यं, केनचिदपि न शक्यम्। व्यञ्जना अङ्गीकरणीया एव आपतति, किन्तु अन्ये अद्यापि नाङ्गीकुर्वन्ति। किं कारणं? पूर्वग्रन्थेषु व्यञ्जनावृत्तिः न उक्ता अस्ति, तस्मात् नाङ्गीक्रियते। नैयायिकादयः तथा उक्तवन्तः, गौतमं तु पार्श्वे स्थापितवन्तः, तत्र लज्जा नास्ति। शिष्टत्वं तत्र न प्रदर्श्यते। अत्र तु शिष्टत्ववेषः प्रदर्श्यते, शिष्टत्वमेव नास्ति तत्र। व्यञ्जनाखण्डकाः सर्वे एव तादृशाः। वेदान्त परिभाषादिषु ग्रन्थेषु व्यञ्जना इति काचित् वृत्तिः साहित्ये इत्युक्तवन्तः। साहित्ये अस्माकं न भवति। तेपि भूलोके एव सन्ति, मानवशब्दानेव प्रयुञ्जते। अस्माकं शब्दाः सन्ति चेत् तत्र वृत्तित्रयमस्ति एव, न संशयः। व्यञ्जना नाङ्गीक्रियते चेत् प्रायः 35–40% मन्त्राणाम् अर्थनिरूपणमेव न शक्यं वेदे। व्यङ्ग्यार्थग्रहणेनैव अर्थनिरूपणं शक्यमस्ति, अन्यथा न भवति। आत्मानं रथिनं विद्धि, शरीरं रथमेव तु, बुद्धिं तु सारथिं विद्धि, न प्रग्रहमेव च। व्याख्यातु अभिधया लक्षणया च व्याख्यातु परं वक्ष्यामः, न शक्यं। द्वासु पर्णा सयुजा सखायौ समानं वृक्षं परिषस्व जाते। एकमेव वृक्षमाश्रित्य द्वौ पक्षिणौ स्तः। तत्र एकः पक्षी स्वादुफलम् अत्ति, अपरः अनश्नन् अभिजाकशीति, सन्तोषेण तिष्ठति, तृप्तः तिष्ठति। एकमेव वृक्षमाश्रित्य द्वौ पक्षिणौ इति वेदमन्त्रे। विवरणोतु पश्यामः। व्यञ्जनां विना विवरणोतु। अद्वैत वेद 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 वेदांत संप्रदायः भवतु, यः कोऽपि भवतु, यत्र मानवीय शब्दाः प्रयुज्यन्ते तत्र व्यञ्जना अस्ति। व्यञ्जना अस्ति इति कारणादेव भाषायाः सौन्दर्यं भवति, सारवत्ता अपि सिद्ध्यति। सर्वं वाच्यस्तरेण उच्यते चेत् सौन्दर्यमेव न भवति।
तस्मात् सर्वैः अङ्गीकर्तव्यं साहित्ये इति वक्तुं न शक्यम्। व्यञ्जना नाम कीदृशी इत्येव यैः न ज्ञायते तैः उक्तं साहित्ये महात्मा गान्धीवत्। क्वालिफिकेशन् प्राप्तमस्ति वेदान्तशास्त्रे, परिभाषाग्रन्थे उक्तवान् व्यञ्जना नाम साहित्यादिषु भवति। महात्मा गान्धी उक्तवान्, सः मूलतः लायर् अस्ति, सः तत्त्वशास्त्रप्रतिपादक एव भाषते। क्वालिफिकेशन् अन्यत्र, भाषणम् अन्यत्र। वेदान्तपरिभाषाकारः अपि तादृशेव महात्मा गान्धीवद् दूष्यः इति अस्माभिरुच्यते। अस्माकं पुरस्तादागत्य प्रतिपादयतु, पश्यामः। भवतां गोष्ठ्यां भवतां पत्न्याः पुत्रादीनां पुरस्तात् मया एवं प्रतिपादितम् उच्यते। अस्माकं पुरस्तात् वदतु। भवतः पत्नी पुत्रादय कहते ओ बहु सम्यक्, सम्यक् अस्ति, अस्माकं एवं वदति। वयं नाङ्गीकुर्मः। काकस्य कश्चन काकः उक्तवान्, मम वीणाकण्ठः इति नाम अस्ति, प्रशस्तिः प्रदत्ता अस्ति। बहुकालपर्यन्तं तथैव जातं वीणाकण्ठः इति प्रशस्तिः। ओ कः प्रदत्तवान् इति कश्चन धीरः पृष्टवान्। तव कृते वीणाकण्ठः इति प्रशस्तिं कः प्रदत्तवान्? ओ शृगालः दत्तवान्। प्रशस्तिः प्राप्यते, किन्तु केन प्रशस्तिः दत्ता? तत्रैव सर्वमस्ति। भवान् व्यञ्जनां निराकुर्वन्नस्ति, साहित्यशास्त्रे एव इति परिधिं निर्मान् अस्ति। केषां पुरस्तात् भो? केषां पुरस्तात् त्वया उक्तं? न शक्यम्। परीक्षा अस्ति।